चिन्तयेदेकया बुद्ध्या महापुरुषमीश्वरं श्रीपुष्टात्मा विधिसारथि मनस्यैकाग्रया बुद्ध्या भवत्यखिलात्मनि वासुदेवे समादाय चचारः प्रयोजनम् तस्या प्रादुर्भूतातो भगवानादिपुरुषो पीतवासः चतुर्बाहुः चतुर्गदाधरो कमनेत्रिगोचरं वीक्ष्य सहसोत्थाय सादरं नमामि भूरुकायिनो दण्डवत् प्रीतिबिहुवलाः सोत्थाय बन्धाजलिरीडुतमिस्थिता नोत्से आनन्दजलाकुलेक्षणा बभूव तूष्णीं कुलकाकुलाकृतिः तद्दर्शनात् सुखवत्कात्रवेपथु प्रीत्यासने गदगदया गिरा हरिं तुष्टावसादे विदितिं कुरुद्वः उद्वीक्षतीं सा पिबतीव चक्षुषा रमापतिं यज्ञपतिं जगत्पतिमतिथिरुवाच यज्ञेश यज्ञपुरुषा चतुतीर्थपादौ तीर्थस्रवो श्रवणमङ्गलनामधेयौ आपन्नलोकजिनो वशमोदयाद्यौ सन्नहृदीश भगवन्नशदीननाथौ विश्वाय विश्वभवनसिद्धसंयमाय स्वैरं प्रीतिपुरुषक्तिगुणाय पुं श्रद्धाय सद्बुद्धिपूर्णबोधो व्यापादितात्मतमसि हरिः नमस्ते आयुः परं बपुरभीष्टतुल्यलक्ष्मी द्यो भूतशासकर्योगुणादिवर्ग ज्ञानं च केवलनमनन्त भवन्ति दुष्टा तत्तो नृणां दुर्लपद्मजयादिराशि श्रीशुरुवाच अजित्येवं सुराजन् भगवान् पुष्करेषु शीतज्ञाधरभूतानामिति होवाच भारत श्रीभगवानुवाच देवमाच भवत्या मे विज्ञातं चिरकांक्षिणं यजपत्नये श्रीशिवनां त्यावितानां सदानुदं तान् विनिजित्य समरे दुर्मदानसरसभां प्रतिलब्धजयश्रीपुत्रय शैवासुरम् इन्द्रजयश्री स्वतमेरथानां यदुपीडिनां श्रीयुगन्तीं आराध्य कृष्णम् इच्छसि दुःखिता आत्मज्ञान सुमृतास्त्वं प्रत्याहृति यशस्यो आयोगनाथे सूर्योचनाथ अपारणीयामति यत्तेन कुलेश्वर विप्रगुप्ता न विक्रमस्तत्र शोकं ददाति अथाप्युयायो मम देवी चिन्त्य सन्तोषितस्य प्रतिचर्यया ते ममार्चनं नारतिगन्धमन्यदा सन्तानुरूपं फलेषु तत्पात् त्वयार्चिता चामप्युक्ते पयोक्तेनानुगणमसमेटितो सांसेन पुत्रतमुपेतिरेषुतां भूतासमाधिष्ठितो उपदाव पतिं भद्रे प्रजापतिमकल्मषं मां च भावते पत्यामेवं रूपमवस्थितम् नेतदपरस्मामाख्येयं पृष्ठयापि कथञ्चन सर्वं सम्पदे देवी देवं तुल्यं सुसंहितं श्रीशुर्वाच एतावदुक्ता भगवान् तत्रैवन्तर्दीयतोऽतिथिर्दुर्लभं लब्धाचरे हरिजन्मात्मनि गुरुं पातावदपतिं मिथ्यापर्यातरकृतिवत्सदय समाधियोगिनो पश्यपतिमुच्यत प्रविष्टमात्मनि हरिरंसं यावतस्ते क्षणो सोजित्यां वीर्यमादत्ततपदार्जुन आरण्यग्निं यथा निलो हरिधिष्ठितं गर्भं जयो रुगुराय भगवन् रुक्तं नमोस्तुते नमो ब्रह्मणदेवाय त्रिगुणाय नमो नमः नमस्ते कृष्णगर्भाय वेदगर्भाय वेदसेति नामाय सुपृष्ठाय सुविष्टाय विष्णवे समाधिरन्तो भुवनस्य मध्यम् अनन्तशक्तिं गुरुं यमाहु कालो भवानाक्षपति विश्वं सोतो यथान्तपतिनं नवीनं ममे प्रजानां श्रीजङ्गमानां प्रजापतिम्